श्री सत्यनारायणाष्टकम्। श्री सत्यनारायणाष्टकम्। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याण पारायणं देवगो विप्ररक्षार्थ सद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं श्री सत्यनारायणाष्टकम्। दक्षिणे यस्य गङ्गा शुभाशोभते राजते सारमा यस्य वामे सदा यः प्रसन्नाननो भाति भव्यश्च तं श्री सत्यनारायणाष्टकम्। सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभिनाशनाय स्मरेत् पीडितः पूर्णकृत्यो भवेत् तं सत्यनारायणाष्टकम्। वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रियः सर्वभूताश्रयं तं हि विश्वम्भरं श्री सत्यनारायणाष्टकम्। ब्राह्मणः साधु वैश्यश्च तुङ्गध्वजो ये भवन् विश्रुता यस्य भक्त्यमरा लीलया यस्य विश्वं ततं तं विभुं श्री सत्यनारायणाष्टकम्। येन च ब्रह्मबालाऋणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं श्री सत्यनारायणाष्टकम्। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं श्री सत्यनारायणाष्टकम्। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै श्री सत्यनारायणाष्टकं सम्पूर्णम्। श्री सत्यनारायणाष्टकम्। श्री सत्यनारायणाष्टकम्। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याण पारायणं देवगो विप्ररक्षार्थ। मोक्षार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं श्रीसत्यनारायणाष्टकम्। दक्षिणे यस्य गङ्गा शुभाशोभते राजते सा रमा यस्य वामे सदा यः प्रसन्नाननो भाति भव्यश्च तं श्रीसत्यनारायणाष्टकम्। सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभिनाशनाय स्मरेत् पीडितः पुण्यकृत्यो भवेत् प्रसादाच्च तं सत्यनारायणाष्टकम्। वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रियः सर्वभूताश्रयं तं हि विश्वम्भरं श्रीसत्यनारायणाष्टकम्। ब्राह्मणः साधु वैश्यश्च तुङ्गध्वजो ये भवन् विस्तृता यस्य भक्त्यमरा लीलया यस्य विश्वं ततं तं विभुं श्रीसत्यनारायणाष्टकम्। येन च ब्रह्मबालाऋणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं श्रीसत्यनारायणाष्टकम्। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं श्रीसत्यनारायणाष्टकम्। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै श्रीसत्यनारायणाष्टकं सम्पूर्णम्। श्रीसत्यनारायणाष्टकम्। श्रीसत्यनारायणाष्टकम्। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपारायणं देवगोविप्ररक्षार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं श्रीसत्यनारायणाष्टकम्। दक्षिणे यस्य गङ्गा शुभाशोभते राजते सा रमा यस्य वामे सदा यः प्रसन्नाननो भाति भव्यश्च तं श्रीसत्यनारायणाष्टकम्। सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभिनाशनाय स्मरेत् पीडितः पुण्यकृत्यो भवेत् यत्प्रसादाच्च तं सत्यनारायणाष्टकम्। वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रियः सर्वभूताश्रयं तं हि विश्वम्भरं श्रीसत्यनारायणाष्टकम्। ब्राह्मणः साधु वैश्यश्च तुङ्गध्वजो ये भवन् विस्तृता यस्य भक्त्यमरा लीलया यस्य विश्वं ततं तं विभुं श्रीसत्यनारायणाष्टकम्। येन च ब्रह्मबालऋणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं श्रीसत्यनारायणाष्टकम्। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं श्रीसत्यनारायणाष्टकम्। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै श्रीसत्यनारायणाष्टकं सम्पूर्णम्। श्रीसत्यनारायणाष्टकम्। श्रीसत्यनारायणाष्टकम्। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याण पारायणं देवगोविप्ररक्षार्थ सद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं श्रीसत्यनारायणाष्टकम्। दक्षिणे यस्य गङ्गा शुभाशोभते राजते सारमा यस्य वामे सदा यः प्रसन्नाननो भाति भव्यश्च तं श्रीसत्यनारायणाष्टकम्। सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभिनाशनाय स्मरेत् पीडितः पुण्यकृत्यो भवेत् यत्प्रसादाच्च तं सत्यनारायणाष्टकम्। वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रियः सर्वभूताश्रयं भूताश्रयं तं हि विश्वम्भरं श्रीसत्यनारायणाष्टकम्। ब्राह्मणः साधु वैश्यश्च तुङ्गध्वजो ये भवन् विश्रुता यस्य भक्त्यमरा लीलया यस्य विश्वं ततं तं विभुं श्रीसत्यनारायणाष्टकम्। येन चा ब्रह्मबालाऋणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं श्रीसत्यनारायणाष्टकम्। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं श्रीसत्यनारायणाष्टकम्। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै। श्रीसत्यनारायणाष्टकं सम्पूर्णम्। श्रीसत्यनारायणाष्टकम्। श्रीसत्यनारायणाष्टकम्। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याण पारायणं देवगोविप्ररक्षार्थ सद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं श्रीसत्यनारायणाष्टकम्। दक्षिणे यस्य गङ्गा शुभाशोभते राजते सारमा यस्य वामे सदा यः प्रसन्नाननो भाति भव्यश्च तं श्रीसत्यनारायणाष्टकम्। सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभिनाशनाय स्मरेत् पीडितः पुण्यकृत्यो भवेत् तं सत्यनारायणाष्टकम्। वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रियः सर्वभूताश्रयं तं हि विश्वम्भरं श्रीसत्यनारायणाष्टकम्। ब्राह्मणः साधु वैश्यश्च तुङ्गध्वजो ये भवन् विश्रुता यस्य भक्त्यमरा लीलया यस्य विश्वं ततं तं विभुं श्रीसत्यनारायणाष्टकम्। येन चा ब्रह्मबालाऋणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं श्रीसत्यनारायणाष्टकं सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं श्रीसत्यनारायणाष्टकम्। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै। श्रीसत्यनारायणाष्टकं सम्पूर्णम्।